अवकुण्डितो भव सुप्रीतो भव सुप्रसन्नो भव वरदो भव स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकं तावत् त्वं प्रतिभावेन कुशलेनमादरः तस्मान्नमामहो यस्य क्षयाय जिन्मताम् आपो यस्य संगते अप्सु मे सोमो अब्रवीदन्तन् विश्वानि भेषजान् अग्निं च विश्वशम्भुवमापश्च विश्वभेषजैः गौरीमिमास विनानि तक्षत्ते कपदे द्विपदेशानि दुष्पदे अष्टापदे नवपदे बभूषि सहस्रा अक्षरा परमेभ्यो मन्योगं शिताविशद ॐ शुक्रमसिज्योतिरसितेजोऽसि देवोऽवस्तवितो पुनः तच्चिन्नेन भद्रे वसो सूर्यस्य रश्मिभिः ॐ मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वेकसन्तोषधेः मधुदन्तमधुवशोमधुमत्पातिमधुनचः मधुद्यो यस्मनः पिता मधुमान्नो वनस्पतिर्मधुमानं वस्तु सूर्यः माध्वेर्गावो भवन्तः ॐ साधुः पवस्व दिव्याय जन्मने साधुरिन्द्राय शिवसौरामने साधुरिन्द्राय वराय बृहस्पतये मधुमाभ्याम् ॐ योपां पुष्पं वेद पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा अपास्करि प्रसूतास्तानो मुञ्चन्तुर्महसः नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयेभ्यो भिषकम् अहेयुष्टशर्णानां जगमयं सर्वाचयान् धान्यः असौ यस्ताम्रो अरुणोदभ्यस्तमेमहे असौ योपसंप्रैणं गोपादशन्नलहार्यः उदयनं विश्वाभूतानि सविष्टो गणयातिनः नमोऽस्तनेलग्रीवाय सहस्राक्षाय मेधुषे अध्याये अस्य सत्त्वानाहन्तेभ्यो नमः प्रपञ्चधन्वनस्वभुवरात्र्योऽन्यां याश्च देहस्तैषवः पराता भगवो सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनाङ्गे निशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वश्विञ्जराय कृषिमदे पतेनां पतये नमो नमः वृक्षाय व्याधिनेन्नानां पतये नमो नमः हरिकेशायोपवे नमस्ते अस्मायुधायानादराय विष्णवे पुराभ्यां नमः नमः बाहुभ्यां नवधन्मये परिते धन्मनो हेतिरस्मान् वृणक्क विश्वतः अथो येषुस्तवारे अस्मन् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनाङ्गे निशान्तपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वश्विञ्जराय कृषिमदे पतेनां पतये नमो नमः वृक्षाय व्याधिनेन्नानां पतये नमो नमः हरिकेशायोपवे भ्यो अम्नातपतिभ्यश्च नमो नमो गणेभ्यो गणपतिभ्यश्च नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः हरिकेशाच्युतभ्यश्च नमो नमः दिव्योभ्यश्च नमो नमः रतेभ्यो रतभ्यश्च नमो नमः सेनाभ्यश्च नमो नमः चतुर्भ्यः संग्रहेभ्यश्च नमो नमः स्तक्षभ्यो तत्कालेभ्यश्च नमो नमः कुलालेभ्यः कर्मालेभ्यश्च नमो नमः ध्वनिष्ठे गणदिशालेभ्यश्च नमो नमः ईश्वरद्वारभ्यश्च नमो नमः मृगेभ्यश्च नमो नमः स्वभ्यश्च नमः भवाय ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ भालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सर्वसिद्धिप्रदाय नमः ॐ श्रीमहागणपतये नमः नाम पूजां समर्पयामि ॐ मित्राय नमः ॐ रवये नमः ॐ सूर्याय नमः ॐ भानवे नमः ॐ खगाय नमः ॐ हिरण्यगर्भाय नमः ॐ पूष्णे नमः ॐ मरीचये नमः ॐ आदित्याय नमः ॐ अर्काय नमः ॐ भास्कराय नमः श्री सूर्यनारायण स्वामी नमः नाम पूजां समर्पयामि चतुर्बाहु संयुक्ताय नमः कनकांगलिकेयूरभूषिताय नमः बृहत् सौवर्ण सौन्दर्यवसनाय नमः बृहन्नतं विविधसज्जात्मैकस्वरूपाय नमः वज्रमाणिक्यकनकैर्गाय नमः कस्तूरितिकोणनासिताय नमो नमः भस्मरेखाङ्कितलसन्मस्तकाय नमो नमः विकचाम्बोरुहृदयलोचनाय नमो नमः सरच्चाम्पेयपुष्पाभनासिकाय नमो नमः
लसत्काञ्चनटाटङ्गयुगलाय नमो नमः मणिदर्पणसङ्कासिकपोलाय नमो नमः ताम्बूलपूरितस्मेरवदनाय नमो नमः सुपक्वदाडिनीर्जनाय नमो नमः कम्बभूगसमच्छायकन्धराय नमो नमः स्थूलमुक्ताभतयोऽस्मान् धूर्वतिदन्धूर्वयं वयं धूर्वामः धूपमाघ्रापयामि दीपं दर्शयामि उद्देप्यस्तु जातवेदो भग्नं निवृत्तिं मम पशुगुश्च मह्यमावह जीवनं च दिशो दिशा मानो हि पुंसेज्जातवेदो कामस्त्वं पुरुषं जगत अभिभ्रदग्नागहि श्रिया मा परिपातय आवादिदेवताभ्यो वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमस्तभूतमनाय मनो ఈ పోస్ట్ నచ్చితే లైక్ కొట్టండి లేదంటే కామెంట్ చేయండి బట్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి